विवक्षितः इति निश्चीयते। श्रीमते रामानुजाय नमः। वेदान्तदीपे प्रथमाध्यायस्य प्रथमं सूत्रं तत्र उपोद्घातग्रन्थः अनुवर्तनभागः। श्रुतिस्मृतिसूत्रेषु सर्वत्र भेदे निर्दिष्टे चिदचिदीश्वरस्वरूपभेदः स्वाभाविको विवक्षितः इति निश्चीयते। आदौ ग्रन्थस्य आरम्भे अत्र चेतनः प्रत्यगात्मा एवञ्च शेषितया च अत्यन्तविलक्षणः परमात्मा निरूपितः इत्युक्तम्। प्रत्यगात्मा कीदृशः इति चेत् स्वरूपतः स्वभावतश्च अत्यन्तविलक्षणः। एवमेव स्वरूपतः स्वभावतः अत्यन्तविलक्षणः परमात्मा इति आदौ यत् प्रतिज्ञातं तदेव अत्र इदानीम् उपपाद्य दर्शयति। तदानीं वक्ति श्रुत्याधारेण स्मृतिवचनाधारेण च सर्वत्र भेदनिर्देशः एव दृश्यते। सर्वत्र इति चेत् श्रुतौ स्मृतौ सर्वत्र इत्यर्थः। यदि भेदः एव निर्दिष्टः तर्हि सः भेदः औपाधिकः इत्येवं रूपेण उच्यमानः पक्षः निरस्तः भवति। अतः स्पष्टयति चिदचिदीश्वरयोः चिदचिदीश्वराणां चित् अचित् एवञ्च ईश्वरः चित्तत्वानामपि सर्वेषां परस्परं भेद एव। चितः अचिदासः अपि भेदः एव। चिदचिदीश्वरयोः परमपुरुषेण सह अपि सर्वथा भेद एव। सः भेदः अत्रापि भेद एव, मोक्षावस्थायामपि भेद एव, अभेदः नास्ति। अतः स्पष्टरूपेण सर्वत्रापि भेदस्यैव उपपादनात् श्रुतौ स्मृतौ तदनुगुणत्वेन रूपेण सूत्रेष्वपि उपपादितत्वात् चिदचिदीश्वर स्वरूपभेदः यो वर्तते सः स्वाभाविकः एव भेदः विवक्षितः। औपाधिकः भेदः एषः अस्माभिः कथमपि न विवक्ष्यते। अस्माभिः किमर्थं न विवक्ष्यते इति चेत् श्रुतिः न विवक्षति। अतः श्रुतौ स्मृतौ अपि औपाधिकः भेदः न विवक्षितः, प्रत्युत स्वाभाविकः एव भेदः विवक्षितः। स्वाभाविकभेदस्यैव प्रतिपादनं श्रुतिः अपि करोति, स्मृतिः अपि करोति, सूत्रादिकमपि उपपादयति इत्येव निश्चीयते। एवं रूपेण निश्चयात् अन्ये भिन्नमतीयाः यन्निर्णयं कुर्वन्ति श्रुतौ स्मृतौ च उपपाद्यमानम् औपाधिकमेव भेदमिति तत् नाङ्गीक्रियते इत्यर्थः। परन्तु श्रुतौ स्मृतौ अपि कुत्रचित् अभेदः प्रतिपाद्यमानः वर्तते खलु। यथा भेदः प्रतिपाद्यमानः वर्तते तथा अभेदः अपि प्रतिपाद्यमानः वर्तते। तत्त्वमसि, अहं ब्रह्मास्मि, अयमात्मा ब्रह्म, सर्वं खल्विदं ब्रह्म इत्यादि वचनं स्पष्टरूपेण अभेदं प्रतिपादयतीव भाति खलु।
अत एव खलु ते अभेदमेव मुख्यरूपेण उपपाद्यमानम् इति उपपादयन्ति। उपपाद्यमानः भेदः गौणः इत्येवं रूपेण वर्णयन्ति। यदि भवन्तः सिद्धान्तिनः भेद एव स्वाभाविकः उपपाद्यते इति निर्णयं कुर्वन्ति, तर्हि अभेदः यः उपपाद्यमानः वर्तते सः गौणः इत्यङ्गीक्रियते वा? यदि सः गौणः इत्येवं रूपेण अङ्गीक्रियते तर्हि तदुपपाद्यमान श्रुतीनां वाक्यानां वेदवाक्यानां गौणत्वमेव मुख्यं प्रामाण्यं नायाति इत्यादि सन्देहाः अपि उद्भवेयुः। अतः स्पष्टयन्ति इदानीमत्र सर्वं खल्विदं ब्रह्म तज्जलान् इत्यादि वाक्यादिकं स्वीकृत्य परस्य ब्रह्मणः यद् इति तदनन्यत्वमारम्भणशब्दादिभ्यः इति परस्य ब्रह्मणः कारणत्वं कृत्स्नस्य चिदचिदात्मकप्रपञ्चस्य कार्यत्वं कारणात् कार्यस्य अनन्यत्वम् उच्यमानमेव उपपद्यते। सर्वं खल्विदं ब्रह्म इत्यत्र उपपाद्यते, तत्त्वमसि इत्यत्र उच्यते, अहं ब्रह्मास्मि इत्यत्र उच्यते। न केवलं तावदेव स्मृतिवचनमपि श्रुतिवचनमपि क्षेत्रज्ञं चापि मां विद्धि इति वदति। मां क्षेत्रज्ञमपि विद्धि, क्षेत्रज्ञमपि मामेव विद्धि इत्युपपादयति। जीवः अपि अहमेव अन्यः न इति अभेदोपपादनमस्ति खलु। एवञ्च सूत्रकारः अपि वदति तदनन्यत्वं, तस्य अन्यत्वम् इति चेत् भेदः, तस्माद् अन्यत्वं न, तस्मात् अनन्यत्वम्, अनन्यत्वं नाम अभेदः। कथमुच्यते? आरम्भणशब्दादिभ्यः। अहमेव बहु भवामि इत्येवं रूपेण स्वयं वक्ति परमपुरुषः। सदेवेदमग्र आसीत् एकमेव अद्वितीयं, स्वयमेव अहं बहु भवामि बहुस्यां प्रजायेयेति। अहमेव बहु भवामि इति प्रतिज्ञां करोति चेत् परं ब्रह्मैव बहु अभवत्। यद् बहु वर्तते तत्सर्वमपि परं ब्रह्मैव इत्यर्थः। अभेदः एव खलु। इति चेत् एतत् सर्वम् अभेदवचनादिकमपि वर्तते, परन्तु तत् अभेदवचनादिकं सर्वमपि शरीरशरीरिभावायत्तम्। कारणं ब्रह्म कार्यं ब्रह्म इति अनयोः द्वयोः अपि एकभावस्य आधारेण उच्यमानम्। यथा घटः अस्ति, स च घटः कः? मृदयं घटः इत्युच्यते। कारणावस्थायां मृद्रूपेण आसीत्, इदानीमपि मृद्भावेनैव आलोक्यते मृदयं घटः इति। तदानीम् अभेदस्य दर्शनं कीदृशमिति चेत् कारणात् कार्ये अनन्यत्वं। कारणं किमासीत्? मृदासीत्। कार्ये किं भवेत्? मृदेव भवेत्। अतः मृदात्मकोऽयं घटः इत्युच्यते। कारणकार्ययोः अनन्यत्वम् अभेदः। तदाधारेणैव सर्वं खल्विदं ब्रह्म, अयमात्मा ब्रह्म, अहं ब्रह्मास्मि, तत्त्वमसि इत्यादि निखिलमपि वचनमागतम्। अतः श्रुतौ उच्यमान अभेदवचनानां कृते विरोधः नास्ति। अभेदवचनानां कृते गौणं प्रामाण्यमपि नास्ति, मुख्यमेव प्रामाण्यम्। उपपादनं तु शरीरशरीरभावायत्तम् अभेदवचनादिकम्। तद्वदति स्पष्टरूपेण सर्वं खल्विदं ब्रह्म तज्जलानिति शान्त उपासीता। इदं सर्वं ब्रह्मैव खलु।
अतः सर्वं ब्रह्मा इति उपशांत मनः भूत्वा उपासनं कुर्वीत उपासीत इति विधानं विधिः किमिति तज्जलानिति तज्जं तल्लं तदनम् अतः तज्जलान् इति उच्यते तस्मात् तज्जं नाम तस्मात् जायते इति तज्जं तल्लम् इति चेत् तस्मिन् लीयते इति तल्लम् तदनम् इति चेत् यद् तम् अत्ति इति तदनम् अनं नाम अन्नम् अत्ति इति अनम् अश्नाति तस्मात् अश्नाति तस्मिन् लीयते तस्मात् जायते तमेव अत्ति भुङ्क्ते इत्यर्थः अतः परमपुरुषात् जायते परमपुरुषे लीयते परमपुरुषादेव भुज्यमानं भवति रक्ष्यमाणमपि भवति अतः निखिलमपि परं ब्रह्मायत्तं परब्रह्मात्मकम् अतः शान्तः सन् इदं सर्वं ब्रह्मा ब्रह्मात्मकम् इति उपासीत सर्वत्रापि ब्रह्मैव परमपुरुषः एव पूर्णपुरुषोत्तमः एव अन्तर्यामिरूपेण निवसमानः वर्तते अपरमपि वचनं वर्तते वाचारम्भणं विकारो नामधेयं मृत्तिकेत्येव सत्यम् विकारः यो वर्तते सः सर्वोऽपि वाग्व्यवहारः एव वागारम्भः एव घटः पटः कुड्यं कुसूलम् इत्यादि भिन्न भिन्न शब्दैः मृत्तिकातः उत्पद्यमानानि वस्तूनि यानि वर्तन्ते घटः शरावः अस्ति खलु घटिका कुड्यं सर्वमपि शब्दव्यवहारः एव एकैकम् आकारं प्राप्नोति चेत् एकैकः शब्दव्यवहारः भवति विद्यमानं किं तत्र इति चेत् घटेपि मृत्तिका एव शरावेपि मृत्तिका एव घटिकायामपि मृत्तिका एव कुड्येपि मृत्तिका एव मृत्तिकातः भिन्नं किमपि नास्ति सर्वं तु केवलं वाचारम्भणं विकारः वाचारम्भणं विद्यमानं मूलतत्त्वं तु मृत् यथा तन्तुभिः एवम् आकारः दीयते चेत् उत्तरीयमिति किञ्चित् बृहदाकारं यच्छामः चेत् तदानीं वस्त्रम् इति कच्छार्थं भवति खलु वस्त्रम् इति एतद् उपवस्त्रम् इति तदेव लघु भवति चेत् किञ्चित् तदानीं टवल् करवस्त्रम् इत्येवं रूपेण उच्यते तस्यैव किञ्चित् आकारः अन्यरूपेण दीयते चेत् तदेव जुब्बा इति भवति अथवा ध्रियमाणम् एकम् अन्यत् वस्तु भवति नाम विद्यमानं किमिति चेत् अन्ततो गत्वा तन्तुः एव विद्यमानं किम् इतोपि अन्तः गत्वा पश्यामः चेत् काटन् कार्पासः एव कार्पास एव सत्यम् अन्यत् सर्वं विकारः विकारो नामधेयं कार्पास एव सत्यं विकारो नामधेयं मृत्तिकेत्येव सत्यम् इति श्रुतिः वदति पश्यन्तु एवञ्च यत् प्रपञ्चे घटः पटः कुड्यं कुसूलं भवनं छत्रं रामप्रियः रङ्गनरसिंहप्रियः एवञ्च वासुदेवः एवं अन्यः एवं भिन्नभिन्नशब्दैः उच्यमानः भवति
परन्तु विद्यमानं तत्त्वं किमिति चेत् ब्रह्मैव। कुतः? ब्रह्मैव स्वयं बहु भवामि इत्यवोचत्, प्रतिज्ञाय बहु भवति इत्येवं रूपेण ते उपपादयन्ति। अतः अभेदस्यैव उपपादनम् इति। सत्यं, तत्र सन्देहो नास्ति। ब्रह्मैव बहु भवति, ब्रह्मैव स्वशरीरं विस्तारयति। कारणावस्थायामपि यदा कार्यं न उत्पन्नं तदानीं कारणावस्थायामपि ब्रह्मशरीरे भवानपि आसीत्, एषः अपि आसीत्, सः अपि आसीत्, इदं कंप्यूटर् यन्त्रम्, इदं गणकयन्त्रम्, इदं पुस्तकम्, अहम्, उपनेत्रं सर्वम् आसीत्, परन्तु कारणरूपेण आसीत्, सूक्ष्मरूपेण आसीत्, नाम्ना वक्तुं न शक्येत तथा आसीत्। यदा च परमपुरुषः प्रतिज्ञाय विस्तारमकारयत्, स्वां स्वयं विस्तारितवान्, स्वशरीररूपेण विद्यमानान् सूक्ष्मरूपेण विद्यमानान् अस्मान् विस्तारितवान्, तदानीम् अहं रामप्रियः इति नाम्ना, भवान् वासुदेवः इति नाम्ना, सः नृसिंहप्रियः इति नाम्ना, इदम् उपनेत्रमिति नाम्ना एकैकं भिन्नं भिन्नम् आकारं प्राप्य भिन्न भिन्न शब्दैः अपि उच्यमानः अपि अभवत्। अतः परमपुरुषः एव परं ब्रह्मैव, चिदचिदात्मकं परं ब्रह्मैव चिदचिदात्मक विस्तृत कार्य प्रपंचरूपेण भवति। विद्यमानं तु तत्त्वं तदेव, परन्तु तदेव भिन्न भिन्न आकारेण भिन्न भिन्न नाम्ना उच्यमानो भवति। अतएव भगवान् अपि वदति, सदेव सौम्येदमग्र आसीत्, एकमेव अद्वितीयम् एकमेव आसीत्, सदैव आसीत्, सच्छब्दवाच्यमेव आसीत्, अद्वितीयमासीत्, द्वितीयरहित अवस्थायाम् आसीत्। द्वितीयरहितं तत् एकं चिदचिदात्मकं तत्त्वं, सूक्ष्मरूपं, कारणरूपं, परब्रह्मरूपं, सर्वसमर्थं तादृशमासीत्। एकमेव द्वितीयमासीत्, द्वितीयरहितमासीत्, सत्यं द्वितीयं नासीत्। सूक्ष्मावस्थायां भवति चेत् द्वितीयं न भवत्येव। अतः अस्मत्सिद्धान्तरीत्या विशिष्टमेव एकं तत्त्वं कारणरूपेण अपि आसीत्, विशिष्टमेव एकं तत्त्वं तत् विस्तारमपि प्राप्नोति, स्थूलरूपेण अपि भवति। अतः सदैव सौम्येदमग्र आसीदेकमेवाद्वितीयं तदैक्षत बहुस्यां प्रजायेयेति। तत् एकम् अद्वितीयं परं ब्रह्म ऐक्षत, इच्छामकुरुत, सङ्कल्पमकुरुत। किमिति? अहं बहु भवेयं, बहुस्यां प्रजायेयेति। यदा च प्रतिज्ञामकरोत्, अहं बहु भवेयम् इत्येवं रूपेण चिन्तनं सङ्कल्पमकरोत्, तदानीं झटिति विस्तारार्थं प्रयत्नमकरोत्। तत्तेजो सृजत, तेजसः सृष्टिम् अकरोत्। सन्मूलाः सौम्येमाः प्रजा सर्वाः प्रजाः सदायतनाः सत्प्रतिष्ठाः। यः प्रपञ्चे इदानीं परिदृश्यमानः वर्तते सर्वः अपि, सः सर्वोऽपि सन्मूलः, सच्छब्दवाच्य परब्रह्ममूलः। परब्रह्मैव मूलं तत्कृते, पूर्णस्य प्रपञ्चस्य कृते। अतः इमाः सन्मूलाः, हे सौम्य इत्येवं रूपेण सम्बोधनम्। इमाः सन्मूलाः, यद् इमाः सर्वाः अपि सन्मूलाः। के?
प्रजाः प्रजाः सर्वाः अपि सन्मूलाः सदायतनाः सच्छब्दवाच्य परमपुरुष आयतनाः परं ब्रह्म आयतनाः तदाश्रयाः तदेव आधारः न केवलं तावदेव सच्छब्दवाच्य परब्रह्मणि एव प्रतितिष्ठन्ति तमेव अवलम्ब्य तिष्ठन्ते अहं स्वतन्त्ररूपेण स्थातुं न शक्नोमि प्रपञ्चे विद्यमानः कोऽपि पदार्थः स्वतन्त्रः नास्ति सर्वोऽपि सत्प्रतिष्ठितः एव तदाधारेणैव तिष्ठति सदायतनाः सत्प्रतिष्ठाः अतः सत्प्रतिष्ठितं सदायतनं सदाधारभूतमेव अतः इदं सर्वमपि तदात्मकम् एतदात्मकं परब्रह्मात्मकम् अतः इदं सर्वम् ऐतदात्म्यम् एतदेव आत्मा सर्वेषां कृते एतदात्मनः भावः ऐतदात्म्यम् एतस्य भावः ऐतत् इदं सर्वमपि ऐतदात्म्यम् तदात्मकम् एतच्छब्दवाच्य परब्रह्मात्मकम् इत्यर्थः तर्हि एतदात्मकमेव चेत् एतदेव वर्तते एतत् सर्वं विद्यमानं नास्ति एतत् किञ्चित् कालं भवति पुस्तकम् अधिकं किञ्चित् कालं भवति कंप्यूटर् यन्त्रं किञ्चित् कालं भवति भवान् किञ्चित् कालं भवति अन्यः किञ्चित् कालं भवति अन्यः कश्चित् किञ्चित् दीर्घं भवति परन्तु सर्वेपि गच्छन्त्येव विद्यमानं तत्त्वं किमिति चेत् कारणतत्त्वं तत् एकमेव अतः तत् सत्यं तच्छब्दवाच्यं सच्छब्दवाच्यं परं ब्रह्म यद्वर्तते तत् सत्यं तद्भिन्नम् इदं विकाररूपेण दृश्यमानं सर्वमपि मिथ्याभूतम् इति तेषाम् आशयः वयमपि वदामः तत्सत्यं चिदचित् विशिष्टं ब्रह्म तत् सत्यम् अतः चिदचित् विशिष्टात् ब्रह्मतत्त्वात् एव इदं सर्वमपि सृष्टं भवति कार्यरूपेण अतः एतदपि सत्यम् स आत्मा तत्त्वमसि श्वेतकेतो अतः त्वमसि त्वमपि तदेव असि ब्रह्मैव असि त्वमपि ब्रह्मैव असि अतः परमात्मा वदति मां चेतनमपि मामेव विद्धि क्षेत्रज्ञमपि मामेव विद्धि अतः सः अपि अहमेव तदपि अहमेव भवानपि अहमेव अन्योपि अहमेव क्षेत्रज्ञञ्चापि मां विद्धि सर्वक्षेत्रेषु भारत सर्वत्र क्षेत्रेषु यः क्षेत्रज्ञः वर्तते क्षेत्रं यः जानाति सः क्षेत्रज्ञः शरीरज्ञः सः जीवः तमपि मामेव विद्धि अतः अनेन प्रपञ्चेन सह परब्रह्मतत्त्वस्य कृते कारणतत्त्वस्य कृते अनन्यत्वमेव तदनन्यत्वम् आरम्भणशब्दादिभ्यः वाचारम्भणम् इत्यादि शब्दाः सन्ति खलु अतः विकारः यो वर्तते सः विजृम्भणमेव वाग्वैभवमेव इत्यर्थः विद्यमानं तत्त्वं तु तदेव एकमेव
हम भी बोलते हैं ना, वयमपि वदामः एव खलु, हम सब वयम सर्वेपि अद्य भवामः श्वः गच्छामः, परन्तु परब्रह्म तत्त्वं यद् वर्तते तत्तु नित्यं शाश्वतम्। लोके अपि दिव्यदेशे अपि दिव्यमङ्गलविग्रहः शाश्वतः, वयं तु अशाश्वताः। वयं किञ्चित् कालमागत्य भगवतः सेवादिकं कृत्वा निर्गच्छामः, परन्तु मन्दिरं मन्दिरगतदिव्यमङ्गलमूर्त्यादिकं तत् क्षेत्रं तत्तु शाश्वतं सत्यभूतम्। अतः क्षेत्रज्ञञ्चापि मां विद्धि तदनन्यत्वमारम्भणशब्दादिभ्यः इति अत्र उच्यते। सर्वं खल्विदं ब्रह्मं तज्जलान् इत्यारभ्य एतावत्पर्यन्तम् इत्यर्थः। किमुच्यते? एतावत्पर्यन्तेषु वाक्येषु परस्य ब्रह्मणः कारणत्वमुच्यते। कृत्स्नस्य चिदचिदात्मकप्रपञ्चस्य कार्यत्वम्। एतत् अभेदवाक्यादिकं यद् वर्तते तत्र सर्वत्रापि कार्यकारणयोः अनन्यत्वमुच्यते। कार्यकारणयोः अनन्यत्वम् अस्ति एव। मृत्तिका कारणं, घटः कार्यः, घटः एवञ्च मृत्तिका अनयोः द्वयोः अनन्यत्वम् अभेदः अस्त्येव। अहं पिता, एषः मत्पुत्रः, तर्हि पुत्रः एवञ्च पिता कार्यकारणयोः द्वयोः अनन्यत्वमस्त्येव। अनन्यत्वम् अस्ति, अत एव पितृगताः भावाः पुत्रे अवलोक्यन्ते। अनन्यत्वम् अस्ति कार्यकारणयोः, अत एव कारणगताः गुणाः कार्ये घटादिषु अवलोक्यन्ते। तदेव वदति अत्र परस्य ब्रह्मणः कारणत्वं कृत्स्नस्य चिरचिदात्मकप्रपञ्चस्य कार्यत्वम्। कृत्स्नस्य चिरचिदात्मकप्रपञ्चस्य कार्यत्वं कारणात् कार्यस्य अनन्यत्वं च उच्यमानम्। इदं किं? सर्वं खल्विदं ब्रह्म इत्यादिकं सर्वमपि वाक्यं कार्यकारणयोः अनन्यत्वम् उच्यमानम्। अत एव परमात्मा वदति क्षेत्रज्ञञ्चापि मां विद्धि इति। मत्तः एव सृष्टः, अहमेव बहु अभवम्। अतः क्षेत्रज्ञस्यापि अन्तर्यामी अहमेव। अतः मामपि क्षेत्रज्ञं विद्धि। यतोहि क्षेत्रज्ञः मम कार्यभूतः, मत्तः एव विस्तारं प्राप्तः। अतः अनयोः अनन्यत्वम्। एतत् अनन्यत्वम् उच्यमानमेव उपपद्यते। तर्हि अनन्यत्वम् इदं किमाधारितम् इति चेत् शरीरशरीरिभावादिक आधारितम्। शरीरशरीरिभावः प्रपञ्चपरब्रह्मणोः अथवा जीवपरब्रह्मणोः कुत्र उच्यते? तदपि श्रुतव्येव। तां तैरुच्यमानं तां श्रुतिमपि उपादाय उपपादयति। अत्र
सर्वावस्थस्य चिदचिद्वस्तुनः परमात्मशरीरत्वं परमात्मनश्च आत्मत्वं परमात्मशरीरं किं तत् प्रपञ्चं प्रपञ्चः सम्पूर्णः अपि परमात्मशरीररूपेण विद्यमानः परमात्मशरीररूपेण विद्यमानः प्रपञ्चः इति चेत् भवान् अहम् एतत् पुस्तकं सर्वमपि आगतम् सर्वमपि परब्रह्मतत्त्वस्य कदा कारणावस्थायामपि शरीरं कार्यावस्थायामपि शरीरं तदानीमेव परमात्मा सर्वावस्थास्वपि सम्पूर्णस्य प्रपञ्चस्य आत्मा भवितुमर्हति तदानीमेव सर्वात्मा इति शब्दप्रयोगः योग्यः भवति अतः चिदचिद्वस्तुनः परमात्मशरीरत्वं परमात्मनश्च आत्मत्वं कुत्र उच्यते यः पृथिव्यां तिष्ठन् पृथिव्यान्तरः कुत्र उच्यते इति चेत् यः पृथिव्यां तिष्ठन् यं पृथिवी न वेद यस्य पृथिवी शरीरं सते आत्मान्तर्याम्यमृतः इत्यादिरूपेण उच्यते खलु अन्तर्यामि ब्राह्मणम् परमात्मा पृथिव्यां तिष्ठति पृथिव्यां तिष्ठति इति पृथिवी न जानाति अस्मिन् उपनेत्रे अन्तर्यामिरूपेण परमात्मा तिष्ठति परन्तु अन्तर्यामिरूपेण परमात्मा स्थितः इति उपनेत्रं न जानाति उपनेत्रं यथा न जानीयात् तथा उपविश्य उपनेत्रस्य नियमनं करोति एषः एतस्य धारणं करोति चेत् तेन एतस्य कृते दर्शने क्लेशः न भवति पृथिवी न जानाति उपनेत्रं न जानाति उपनेत्रस्य अन्तः तिष्ठति उपनेत्रस्य सम्पूर्णं नियमनं करोति यथा एतस्मिन् सः उपविश्य नियमयति तथा भवत्सु अपि उपविश्य नियमयति भवान् जीवः जीवस्य अन्तः अपि तत् आयाति प्रविशति उपविशति इत्यर्थः एवमेव एकवारं न 16 कृत्वा तदपि शुक्लयजुर्वेदीयमाध्यन्दिनीशाखायां शुक्लयजुर्वेदीयकाण्वशाखायाम् उभयत्रापि यतोहि काण्वशाखायामपि बृहदारण्यकोपनिषदस्ति माध्यन्दिनीशाखायामपि बृहदारण्यकोपनिषदस्ति उभयत्रापि एतादृशानि वाक्यानि 16 वाक्यानि भवन्ति यः अप्सु तिष्ठन् यः वायौ तिष्ठन् इत्येव सर्वत्रापि आयाति यः पृथिव्यां तिष्ठन् यस्य आत्मा शरीरं य आत्मानमन्तरो यमयति य आत्मनि तिष्ठन् इत्यत्र आत्मा जीवात्मा जीवात्मनः अन्तः अपि तिष्ठति जीवात्मनः अन्तः तिष्ठति इति ये वेदान्तिनः वेदान्तस्य अध्ययनं कर्तुम् उद्युक्ताः ते एव जानन्ति अन्ये तु सर्वे न जानन्ति आत्मनि तिष्ठति अस्माकं नियमनं करोति इति वेदान्ततत्त्वविदः ये वर्तन्ते तद्भिन्नाः न जानन्ति एव आत्मानमन्तरो यमयति
अग्रे यस्य अव्यक्तं शरीरं नाम प्रधानम् एवमेव यस्य अव्यक्तं शरीरम् अव्यक्तं नाम प्रधानम् अव्यक्तमक्षरं शरीरं यस्य मृत्युशरीरम् अक्षरं शरीरं मृत्युशरीरं मृत्युः न वेद अव्यक्तं न वेद तथापि अव्यक्तस्य मृत्योः अपि नियमनं करोति सः यस्य अक्षरं शरीरम् इत्यस्य आशयः जीवः न क्षरति इति अक्षरं जीवः अथवा यस्य अक्षरम् इत्यनेन प्रकृतिः अपि स्वीकर्तुं शक्यते तत्र प्रकृतिः इत्युक्तत्वात् अन्यत्र अक्षरं शरीरम् इत्येवं रूपेण स्वीकर्तुं शक्यते यदि प्रकृतिशब्देनैव सः अव्यक्तशब्देनैव प्रकृतिः स्वीकृता इदानीम् अक्षरशब्देन जीवः स्वीकार्यः एवं सर्वेष्वपि भूतेषु केवलं पृथिव्यां वा जले वा इति न वदति सर्वेष्वपि भूतेषु यदा अंतरात्मरूपेण तिष्ठति इति ते भूतानि न जानन्ति तथापि तेषां भूतानां नियमनं करोति सर्वभूतान्तरात्मा येष सर्वभूतान्तरात्मा भूतजातस्यैव आत्मा अपहतपाप्मा पाप्मा निखिलमपि अपहतं गतम् अपहतं पाप्मा यस्मात् सः अपहतपाप्मा पाप्मा नास्त्येव दोषः नास्त्येव अविद्या नास्त्येव कर्मबन्धः नास्त्येव अतः हेयगुणरहितः हेयप्रत्यनीकः इत्यर्थः अपहतपाप्मा एषः विजरो विमृत्युः विशोकः पश्यन्तु तत्तादृशः अपहतपाप्मा सः कः कारणं विद्यमानः इति चेत् एक एव दिव्यः देवः सः तस्य वाचकशब्दः कः इति चेत् नारायणः योऽयं नारायणः प्रणवेनापि वाच्यः दिव्यः देवः एकः नारायणः स्पष्टरूपेण तत्तादृशस्य वाचकस्यापि शब्दस्य विद्यमानत्वात् अन्यं कमपि देवतान्तरादिकं वा देवतान्तरादिकं वा अन्यं कमपि कारणत्वेन रूपेण न वक्तव्यम् अंतः प्रविष्टः शास्ता जनानां सर्वात्मा तैत्तिरीय आरण्यकवचनम् एषः अन्तः प्रविश्य विद्यमानः सन् व्याप्य विद्यमानः सन् अस्य शरीरस्य शासनं करोति प्रत्येकस्य वस्तुनः अपि अन्तः प्रविश्यैव नियमनं करोति अतः परमपुरुषस्य प्रत्येकस्मिन्नपि वस्तुनि अन्तर्व्याप्तिः अपि अस्ति बहिर्व्याप्तिः अपि अस्ति अतः एव सर्वेषां जनानामेव शासनं करोति अतः सर्वस्यापि शासनं करोति सर्वस्यापि आत्मरूपेण भवति अतः सर्वात्मा इदं मया न उक्तं श्रुतौ एव उक्तम्
इत्यादि श्रुत्यैव उपदिष्टमिति श्रुत्या एव उपदिष्टम् अतः तदनुगुणत्वेन रूपेणैव व्याख्यानं कर्तव्यम् उपपादनं कर्तव्यं तदनुगुणत्वेन रूपेणैव अस्माभिः अपि अवगन्तव्यम् अतः किम् उच्यते सूक्ष्मचिदचिद्वस्तुशरीरः परमात्मा कारणं स्थूलचिदचिद्विशिष्टवस्तुशरीरः कार्यं परमात्मा एव कारणं परमात्मा एव कार्यम् अयं प्रपञ्चः कार्यं ब्रह्म सृष्टेः प्राक् तत् कारणं ब्रह्म कारणब्रह्मापि चिरचिद्विशिष्टं ब्रह्म कार्यब्रह्मापि चिरचिद्विशिष्टं ब्रह्म कारणब्रह्म सूक्ष्मचिरचिद्विशिष्टं ब्रह्म कार्यं ब्रह्म स्थूलचिरचिद्विशिष्टं ब्रह्म कारणब्रह्मणि वाचकशब्दादिकं न भवति कार्यब्रह्मणि वाचकशब्दः अपि बहुविधः भवति सूक्ष्मचिदचिद्वस्तुशरीरः परमात्मा कारणं स एव स्थूलचिदचिद्विशिष्टशरीरः भवति चेत् कार्यं भवति कार्यमिति कारणावस्थायां कार्यावस्थायां च चिदचिद्वस्तुशरीरकतया कारणावस्थायामपि चिदचिद्वस्तुशरीरं कार्यावस्थायामपि चिदचिद्वस्तुशरीरम् अतः तत्प्रकारः परमात्मैव सर्वशब्दवाच्यः तत्प्रकारः नाम सूक्ष्मचिदचिद्वशिष्टशरीरप्रकारः स्थूलचिदचिद्विशिष्टशरीरप्रकारः एव आत्मा स एव परमात्मा स्थूलचिदचिद्विशिष्टः विशिष्टवस्तुशरीरः कारणं कार्यं स्थूलचिदचिद्विशिष्टः शरीरः भवति चेत् कार्यः ये वाक्य सब समझ में आ रहा है ना कार्यं कारणावस्थायां कार्यमिति कारणावस्थायां कार्यावस्थायां च चिदचिद्वस्तुशरीरकतया शब्दः एव भिन्नभिन्नरीत्या उच्यते विद्यमानम् अर्थतत्त्वं तु एकमेव परं ब्रह्म किमिति चेत् चिदचिद्वस्तुशरीरम् कारणावस्थायामपि चिदचिद्वस्तुशरीरं कार्यावस्थायामपि चिदचिद्वस्तुशरीरं कारणावस्थायां सूक्ष्मरूपेण विद्यमानचिदचिद्वस्तुशरीरं कार्यावस्थायां स्थूलरूपेण विद्यमानचिदचिद्वस्तुशरीरम् अतः परमात्मैव वाच्यः अत्रापि किं तत्प्रकारः चिदचिद्वस्तुप्रकारः एकत्र सूक्ष्मचिदचिद्वस्तुप्रकारः परमात्मा वाच्यः अपरत्र स्थूलचिदचिद्वस्तुशरीरः परमात्मा वाच्यः स एव अयम् क्लेशो नास्ति कारणावस्थां पश्यतु तत्प्रकारः परमात्मैव सर्वशब्दवाच्यः इति परमात्मशब्देन सर्वशब्दसामानाधिकरण्यं मुख्यमेव उपपन्नतरम् एवञ्च सर्वत्रापि सर्वं खल्विदं ब्रह्म वाचारम्भणं सन्मूलाः सौम्येमा सर्वाः प्रजाः सदायतनः एषः सर्वोऽपि प्रयोगः मुख्यः एव गौणः न भवति
यतोहि मुक्तस्य तस्य नित्यमुक्तस्य परमपुरुषस्यैव परमात्मनः प्रतिपादनं क्रियते। अतः सर्वशब्द परमात्मैव सर्वशब्द सामानाधिकरण्यम् उच्यते, अतः मुख्यम्। एवञ्च गौणमिति न भवति। सर्वत्र स्वाभाविकः एव स्वरूपभेदः उच्यते, एवञ्च सर्वत्र स्वाभाविकः एव अभेदः उच्यते। शरीरशरीरीभावकृत भेदः उच्यते, अभेदः उच्यते। समानाधिकरण्यं कयोः? समानम् अधिकरणं तयोः द्वयोः सर्वम् एवञ्च ब्रह्म। सर्वशब्देनापि प्रथमा एकवचनमुच्यते, ब्रह्मशब्दस्य शब्देनापि प्रथमा एकवचनप्रयोगः एव क्रियते। समानविभक्तिकत्वमपि अस्ति। समानविभक्तिकत्वरूपसामानाधिकरण्यं तयोः द्वयोः कार्यकारणयोः। अतः सर्वम् इदं ब्रह्म इत्येवं रूपेण उच्यमानं योग्यं भवति। तत् त्वम् इत्येवं रूपेण उच्यमानं तत् कार्यं ब्रह्म, त्वम् इति तत् इति कारणं ब्रह्म, त्वम् इति कार्यं ब्रह्म। समानाधिकरण्यं समानाधिकरण्यं तत् त्वम् एकं, तत् त्वम् असि, तत् त्वम् इति अनयोः द्वयोः कार्यकारणयोः ऐक्यम्। परमात्मशब्देन सर्वशब्दसामानाधिकरण्यं मुख्यमेव। सर्वं खल्विदं ब्रह्म इति सर्वशब्देन सह अपि इदं सर्वं ब्रह्म इति वदति। सर्वमिदम् एवञ्च ब्रह्म, उभयोः समानाधिकरण्यम्। इदं सदेव सत् सामानाधिकरण्यम्। सच्छब्दवाच्येन सह इदम् इति प्रपञ्चस्य सामानाधिकरण्यं, समानविभक्तित्वम्। तदपि उपपन्नतरं, मुख्यमेव उपपन्नतरं, गौणं नास्ति। भवद्भिः औपाधिकः एव भेदः उच्यते इत्युक्त्वा अभेदवचनं मुख्यम् इति उक्त्वा भेदवचनं गौणं रूपं, गौणम् इत्येवं रूपेण उच्यते भवद्भिः, परन्तु अस्माभिः एव न कथ्यते। तदपि मुख्यम्, इदमपि मुख्यम्। अनेन अनेन जीवेन आत्मनानुप्रविश्य नामरूपे व्याकरवाणी। परमात्मा प्रतिज्ञां करोति अहमेव बहु भवेयमिति, तावदेव न, नामव्याकरणं रूपव्याकरणमपि स्वयमेव करोति। व्याकरणद्वयमेतत्, रूपव्याकरणं नामव्याकरणम्। यदा परमात्मा बहु भवति, विस्तारं प्राप्नोति, प्रपञ्चरूपेण भवति, तदानीं तत्तद्वस्तु तत्तन्नाम्ना उच्यमानं भवति। तत्तद्वस्तु तथा स्वरूपेणापि बृहद् भवति। पूर्वं सूक्ष्मरूपेण आसीत्, अहं पूर्वमपि आसम्, इदानीमपि अस्मि। पूर्वं सूक्ष्मरूपेण भगवच्छरीरे नाम विभजन अनर्हरूपेण, रूपविभजन अनर्हरूपेण अयम् इदम् इत्थम् इति वक्तुम् अशक्यत्वेन रूपेण आसम्। परमपुरुषस्य कृपाविशेषेण तदीयशरीररूपत्वात्
ಮಾಂ ಸಹ ವಿಸ್ತಾರಮಕರೋತ್ ಏತಾದೃಶ ಪಾಂಚಭೌತಿಕ ದೇಹ ವಿಶಿಷ್ಟರೂಪೇಣ ಅಕರೋತ್ ಮಾಂ ಏತಾದೃಶ ರಾಮಪ್ರಿಯ ಇತಿ ನಾಮ್ನಾ ಉಚ್ಯಮಾನಮಪಿ ಅಕರೋತ್. अतः व्याकरणेन केवलं शब्दव्यवहारः एव भवति. वेदान्ते परमपुरुषः कारणरूपः खलु. सः शब्दव्यवहारयोग्यमपि करोति, रूपेणापि द्रष्टुम् अवगन्तुं भोक्तुं सर्वकर्मादिकं कर्तुम् उपासितुम् अनुभोक्तुम् अपि योग्यरूपेण करोति. अहमेव नामरूप अनेन जीवेन आत्मना अनुप्रविश्य प्रत्येकमिदं तत्त्वमस्ति इति चेत् एतस्मिन्नपि जीवेन सह अनुप्रविश्य नाम्ना रूपेण च व्याकरणं करोति. मयि अपि जीवेन सह परमात्मा अनुप्रवेशं कृत्वा मत्कृते नामयोग्यतां रूपयोग्यतां च अकरोत्. सः स्वयं प्रतिज्ञां करोति अहमेव करवाणि इति. इतोपि स्पष्टरूपेण तत् सृष्ट्वा तदेवानुप्राविशत् वाक्यं. तत् सृजति, सृष्ट्वा तदेव प्रविशति इति न अनुप्रवेशं करोति. केन सह? जीवेन सह. घटं सृष्ट्वा घटे जीवेन सह अनुप्रवेशं कृत्वा घटं घटशब्दवाच्यं करोति, घटम् एकम् आकारयोग्यं करोति, घटम् एककार्यकरणयोग्यमपि करोति. अतः तदनुप्रविश्य सच्चत्यच्चाभवत्. कारणं कार्यम् उभयमपि तदेव अभवत्. कारणकाले सच्छब्दवाच्यमासीत्, कार्यकाले त्यच्छब्दवाच्यं भवति. त्यत्, तत्, इदम्, एषः, एते इत्येवं रूपेण उच्यमानः भवति. कारणावस्थायां एषः, त्यत्, तत्, एतत्, एते इति उच्यमानः न भवति. पश्यतु, मृत्पिण्डरूपेण यदा भवति तदानीं केवलं मृत् इत्येवं रूपेण एव उच्यमानं. यदा मृत्पिण्डम् उपादाय भ्रममाणचक्रस्य मध्ये संस्थाप्य भिन्न भिन्न आकारं कुलालः यच्छति, तदनन्तरम् एकः शरावः भवति, एकः घटिका भवति, एकः कुड्यरूपेण भवति, एकः भित्तिरूपेण भवति, भिन्न भिन्न स्वरूपं प्राप्नोति. अपरः दीपरूपेण भवति. एवं परमात्मा एकैकमपि सृष्ट्वा तत्तत्स्वरूपः एव भवति. पूर्वं कारणरूपेण आसीत्, इदानीं कार्यरूपेण भवति. सत् त्यत् उभयमपि अभूत्. सत्यच्चत्यच्चाभवत्. निरुक्तञ्च अनिरुक्तञ्च. पूर्वं निरुक्तं नासीत्, तदानीम् अनिरुक्तरूपेण आसीत्. इदानीं निरुक्तं भवति, वक्तुं योग्यं भवति, अतः निरुक्तरूपेण अपि भवति. निरुक्तञ्च अनिरुक्तञ्च तदेव. सत् त्यच्च तदेव अभूत्. सत्यच्यच्चाभवत्. निरुक्तञ्च अनिरुक्तञ्च, निलयनञ्च अनिलयनञ्च. पूर्वं तत्कृते निलयनम् इत्येवं रूपेण नासीत्, इदानीं निलयनरूपेण भवति. एकत्र वक्तुं वसितुं योग्यरूपेण. पूर्वं वसितुं योग्यरूपेण कुत्र आसीत्? कारण पश्यतु, यदा मृत्पिण्डरूपेण भवति तदानीं वसितुं योग्यं न भवति. तद् जलमपि न वासयति. अतः तद् स्वीकृत्य अस्माकं गृहेपि वयं न स्थापयामः. पिण्डं खलु, तत्रैव भवतु इति. यदा जलवसनयोग्यं भवति तत् मृत्पिण्डं घटरूपेण भूत्वा, तदानीं तत् जलं वासयितुमपि योग्यं भवति. जलं वासयितुं योग्यं तद् भवति आश्रयरूपेण. अतः तं घटं स्वीकृत्य अहं गृहस्य अन्तः पाकालयम् आनाय्य संस्थापयामि. तस्य रक्षणमपि करोमि. निलयनञ्च निलयनं.
सत्यत्यच्चाभवत् निरुक्तञ्च निरुक्तञ्च निलयनञ्च निलयनञ्च विज्ञानञ्च विज्ञातञ्च पूर्वम् अविज्ञातम् इदानीं विज्ञातम् सर्वस्वरूपं तदेव अभवत् कारणमेव कार्यमभूत् चेत् तदेव खलु इत्यादि श्रुतिरेव इममर्थम् उपपादयति किमर्थं शरीरात्मभावरूपेणैव इदम् उभयमपि एकतां प्राप्नोति इत्याकारकम् अर्थतत्त्वम् उपपादयति अतः सर्वं खल्विदं ब्रह्म वातारम्भणं विकारो नामधेयं सन्मूलाः सौम्येमाः अहं ब्रह्मास्मि तत्त्वमसि इत्यादि निखिलमपि वाक्यम् एतदाधारेणैव उच्यमानम् सर्वात्मतया अनुप्रविश्य तत्तच्छरीरत्वेन सर्वप्रकारतया स एव सर्वशब्दवाच्यो भवति सर्वत्र आत्मत्वेन रूपेण अनुप्रवेशं करोति अतः यत्र यत्र प्रवेशं करोति तत्र तत्र तद्वस्तु प्रविष्टस्य परमपुरुषस्य कृते प्रकाररूपेण भवति विशेषणरूपेण भवति यथा अहम् एतत् शरीरं प्रविष्टवान् अतः मत्कृते इदं शरीरं विशेषणं भवान् तच्छरीरं प्रविष्टवान् अतः त्वत्कृते तच्छरीरं प्रकारः विशेषणं सः तच्छरीरं प्रविष्टवान् अतः तच्छरीरं तत्कृते विशेषणम् इसलिए हम सबको अलग अलग मानते हैं जानते हैं सः रामप्रियः सः नृसिंहप्रियः एषः वासुदेवः अपरः अन्यः किमर्थमिति चेत् तस्य तस्य प्रकाररूपेण विद्यमानं शरीरं भिन्नं भिन्नम् अतः अहं जीवः एतत् प्रकारः अवतिष्ठामि एवञ्च एतदपि परमात्मनः शरीरम् अहं जीवः अपि परमात्मनः शरीरं भवान् अपि परमात्मनः शरीरं सोऽपि परमात्मनः शरीरम् इदमपि परमात्मनः शरीरम् अतः सर्वत्रापि अन्तर्यामि रूपेण परमात्मा एव वर्तते अतः एतत् प्रकारोऽपि परमात्मा मत्प्रकारोऽपि परमात्मा भवत्प्रकारोऽपि परमात्मा सर्वप्रकारः अपि परमात्मा अतः परमात्मा सर्वप्रकारः अवतिष्ठते प्रपञ्चरूपेण अवतिष्ठते अतः भगवान् प्रपञ्चप्रकारः प्रपञ्च एव तत्कृते विशेषणरूपेण भवति इत्यर्थः तत्तच्छरीरत्वेन तत्तत्प्रकारः सर्वप्रकारतया स एव यदि स एव तत्तत्प्रकाररूपेण भवति तर्हि तैः शब्दैः वाच्यः कः स एव एतत् मत्कृते प्रकारः अतः अहमेव एतत् शरीरेण वाच्यः भवतां स्थूलं शरीरं वा सूक्ष्मं शरीरं वा यद्वर्तते तत् शरीरं भवत्कृते प्रकारः अतः भवच्छब्दवाचकेन भवच्छरीरोऽपि वाचकः वाच्यः भवति ज्ञायते एवं सर्वप्रकारः सर्वशरीरः परमात्मा इति चेत् तैः शब्दैः मुख्यवृत्त्या वाच्यः कः इति चेत् परमात्मा एव अतः सर्वप्रकारतया स एव सर्वशब्दवाच्यो भवति अत एव बहुस्याम् इति बहुभवनसङ्कल्पः परमपुरुषस्य बहुस्यां प्रजायेयेति एकमेव अद्वितीयं तत् परं ब्रह्म कारणावस्थायाम् आसीत् तत् संकल्पं करोति तदैक्षता बहुस्यां प्रजायेयेति अहमेव बहुभवेयम् इति संकल्पः अपि युक्तः अहमेव स्थूल
प्रकारः भवेयम् प्रपञ्चप्रकारः भवेयम् इति सङ्कल्पं करोति। नाम पूर्वं नामरूपविभाग अनर्ह सूक्ष्म अवस्थायामासीत्, इदानीं नामरूपविभाग अर्ह स्थूलदशामाप्नोति। नाम स्थूलदशायाः एव अयं सङ्कल्पः बहुभवनसङ्कल्पः। बहु भवामि इति चेत् कोऽर्थः? स्थूलो भवामि इत्यर्थः। अतः नामरूपविभाग अनर्ह सूक्ष्मचिदचिद्वस्तु शरीरकतया एकधा अवस्थितस्य एकरूपेण अवस्थितस्य परमात्मनः एकं ब्रह्म सद्ब्रह्म कारणं ब्रह्म इत्येवं रूपेण अवस्थितस्य तस्य विभक्त नामरूप चिदचिच्छरीरकतया विभक्त नामरूप चिदचिच्छरीरकत्वम् इति चेत् भवान् अहं सः इत्यादि रूपेण वक्तुं योग्यत्वेन रूपेण द्रष्टुं योग्यत्वेन रूपेण अवगन्तुं योग्यत्वेन रूपेण कार्यकलापादिकं कर्तुं योग्यत्वेन रूपेण विद्यमानं शरीरादिकं प्रपञ्चादिकम्। अतः विभक्त नामरूप चिदचिच्छरीरकतया बहुप्रकारता विषयः अयं बहुभवनसङ्कल्पः बहुस्याम् इति बहुप्रकारता विषयः इति वेदवित् प्रक्रिया इत्येवं रूपेण ये परं वेदं जानन्ति सम्यग् रूपेण तत्तादृशानां प्रक्रिया। अतः सर्वत्रापि श्रुतिषु उच्यमानः जीवपरमात्मनोः नाम चिदचित् विशिष्ट परं ब्रह्म यद्वर्तते तस्य तत्र चिदचित् परमात्मना चिदचित् ईश्वराणां भेदः एव स्वाभाविकः उच्यमानः भवति। एवञ्च अभेदः अपि स्वाभाविकः एव उच्यमानः भवति। तत्र विरोधो नास्ति। भेदः स्वाभाविकः वा औपचारिको वा इति प्रश्नस्य उत्तरः स्वाभाविकः एव इति एवं भेदोऽपि स्वाभाविकः अभेदोऽपि स्वाभाविकः। यत् अतः स्पष्टयन्ति अत्र मुख्यमेव इदम् इति बहुप्रकारता विषयः अयं बहुस्याम् इत्येवं रूपेण विद्यमानः बहुभवनसङ्कल्पः इति वेदवित् प्रक्रिया। तर्हि अन्ये केचन अन्यरीत्या वदन्ति खलु चेत् तद् तैः उच्यमानं श्रुतिस्मृतिसङ्गतं न भवति इति अग्रे दर्शयति। तत् कथमिति अग्रिमे वर्गे आलोकयामः। नमो नमः। श्रीमते रामानुजाय नमः।